శ్రీ వారాహీదేవి అష్టోత్తర శతనామావళి ఓ వరాహవదనాయ నమ వారాహ్యై నమ్మ ఓం వరూపిణ్యై నమ క్రోడాననాయ నమ కోళముఖ్యై నమ జగదాయ నమ ఓం తారుణ్యై నమ విశ్వేశ్వర్యై నమ ఓం శంకి ఓ చక్రి ఓ ఖడ్గశూలగదాహస్య నమ్ ఓ ముసలధారిణ్యై నమ హలసాదిసమాయుక్త నమ్ ఓం భక్తయప్రదాయ నమ ఇష్టాధదాయ నమ ఓరాయ నమ్మ ओम महा गोरा ये ही नमः ओ महा माया ये नमः ओ वार्ताल्ये नमः ओम जगदीश्वर ये ही नमः ओम अंदे अंधिन्ये ही नमः ओम रुंदे रुंधिन्ये ही नमः ओम जम्बे जम्बिन्ये ही नमः ओम मोहे मोहिन्ये ही नमः ॐ स्तम्भे स्तम्भेस्तम्भिन्यै नमः ॐ देवेश्यै नमः ॐ शत्रुनाशिन्यै नमः ॐ अष्टभुजायै नमः ॐ चतुर्हस्तायै नमः ॐ उन्नतभैरवाङ्कस्थाय नमः ॐ कपिललोचनायै नमः ॐ पञ्चम्यै नमः ॐ लोकेश्यै नमः ॐ नीलमणिप्रभायै नमः ॐ अञ्जनात्रिप्रतिकाशाय नमः ॐ सिंहरूढायै नमः ॐ त्रिलोचनायै नमः ॐ श्यामलायै नमः ॐ परमायै नमः ॐ ईशान्यै नमः ॐ नीलायै नमः ॐ इन्दीवरसन्निभायै नमः ॐ गणस्तनसमोपेतायै नमः ॐ कपिलायै नमः ॐ कलात्मिकायै नमः ॐ अम्बिकायै नमः ॐ जगद्धारिण्यै नमः ॐ भक्तोपद्रवनाशिन्यै नमः ॐ सुगुणाय नमः ॐ निष्कलायै नमः ॐ विद्यायै नमः ॐ नित्यायै नमः ॐ विश्ववशङ्कर्यै नमः ॐ महारूपाय नमः ॐ महेश्वर्यै नमः ॐ महेन्द्रितायै नमः ॐ विश्वव्यापि नमः ॐ देव्यै नमः ॐ पशूनाम् अभयङ्कर्यै नमः ॐ कालिकायै नमः ॐ भयदायै नमः ॐ बलिमांसमहाप्रियायै नमः ॐ जयभैरव्यै नमः ॐ कृष्णाङ्गायै नमः ॐ परमेश्वरवल्लभायै नमः ॐ सुधाय नमः ॐ स्तुत्यै नमः ॐ सुरेशान्यै नमः ॐ ब्रह्मादिवरदायिन्यै नमः ॐ सर्वरूपिण्यै नमः ॐ सुराणाम् अभयप्रदायै नमः ॐ वराहदेहसम्भूतायै नमः ॐ श्रोणिवरालसे नमः ॐ क्रोधिन्यै नमः ॐ नीलास्यायै नमः ॐ सुभधायै नमः ॐ अशुभवारिन्यै नमः ॐ शत्रूणां वाग्स्तम्भनकारिन्यै नमः ॐ शत्रूणां गतिस्तम्भनकारिण्यै नमः ॐ शत्रूणां मतिस्तम्भनकारिण्यै नमः ॐ शत्रूणाम् अक्षिस्तम्भनकारिण्यै नमः ॐ शत्रूणां मुखस्तम्भिन्यै नमः ॐ शत्रूणां जिह्स्तम्भिन्यै नमः ॐ शत्रूणां निग्रहकारिण्यै नमः ॐ शिष्टानुग्रहकारिण्यै नमः ॐ सर्वशत्रुक्षयङ्कर्यै नमः ॐ सर्वशत्रुसाधनकारिण्यै नमः ॐ सर्वशत्रुविद्वेषणकारिण्यै नमः ॐ भैरवीप्रियायै नमः ॐ मन्त्रात्मिकायै नमः ॐ यन्त्ररूपायै नमः ॐ तन्त्ररूपिण्यै नमः ॐ पीठात्मिकायै नमः ॐ देवदेव्यै नमः ॐ श्रेयस्कर्यै नमः ॐ चिन्तितार्धप्रदायिन्यै नमः ॐ भक्ता भक्तालक्ष्मीविनाशिन्यै नमः ॐ सम्पत्प्रदायै नमः ॐ सौख्यकारिण्यै नमः ॐ बहुवाराह्ये नमः ओम स्वप्नवाराह्ये नमः ओम भगवत्ये नमः ओम ईश्वर्ये नमः ओम सर्वाराध्याये नमः ओम सर्वमयाये नमः ओम सर्वलोकात्मिकाये नमः ओम महिषनासिनायै नमः ॐ बृहद्वाराह्यै नमः इति स्री महावाराही देवी अष्टोत्तरशतनामावली सम्पूर्णम्